आकाशवाणी सम्प्रति वार्ताः तिवारी अथ वार्ताः राष्ट्रपति पदासीना द्रौपदी मुर्म अफ्रीकी देशानां त्रयाणाम् अन्तर्गतं मलावी देशस्य यात्राया द्वितीये दिवसे अद मलावी गणराज्यस्य राष्ट्रपतिना लाजरस चकवेरा इतमुना साक द्विपक्षीयोपवेशना विधास्यति अद विभिन्न प्रसंग प्रतिनिधि मंडलस्तरीयानि स्तरी उपवेशना विधा राष्ट्रपति राष्ट्रीय युद्ध स्मारक सधिस्थल प्रत्यपि गतिवध राष्ट्रपति ह्य साय एक सामुदायिक का कार्यक्रमे भारतीय प्रवासी कृतवती

भाजपा दलय अध्यक्ष जेपी नड्डा रक्षा मंत्री राजनाथ सिंह गृहमंत्री अमित शाह सभाया भागम इयम सभा राष्ट्रीय संविधान विषय के केंद्रिता आसी आचरणस्य महोत्सव विषय चर्चा सामिता एतस्यां सभायाम् उपस्थितः उत्तराखण्डस्य मुख्यमन्त्री पुष्कर सिंह धामी इत्येष प्रसारमाध्यमेन सह वार्तालापं कुर्वन् उक्तवान् यत् अस्मिन् अवसरे विकसित भारतस्य संकल्पं साधयित् विभिन्नेष् विषयेष् प्रधानमन्त्रिण मार्गदर्शनं प्राप्तवन्तः इति झारखण्ड निर्वाचनम् झारखण्ड विधानसभा निर्वाचनस्य प्रथमचरणीय मतदानाय अधिसूचना अद्य प्रसारयिष्यते अस्मिन् चरणे त्रिचत्वारिंशत् नैर्वाचनिक क्षत्रि मतदानानि भविष्यन्ति नामांकनपत्राणि अस्य मासस्य पञ्चविंशति दिनांकं यावत् पूरयित् शक्यन्ते तदन् अष्टाविंशति दिनांक अन्सन्धि कार्य नामांकन पत्राणां भविष्यति तावत् प्रत्याशिन अस्य मासस्य त्रिंशत् दिनांक नामांकन प्रत्यावर्तनं कर्त् शक्न्वता प्रथमचरणस्य मतदानं નવમ્બર માસદશ દિનાક દ્વિતયરણ વિશતિ દિનાક ભવિષ્ય તત્ર મતગણના નવમ્બર માસ ત્રયોશકે નિર્ધારી વિદેશ રાજ્યમંત્રી પવિત્રા માર્ગેરીટા શનિ રવિવાસર ઇન્ડોનેશિયા દેશ પ્રતિ અસૌ ત્રા રવિવાસરે જકાર્તા રાષ્ટ્રપતે છે प्र बोवो सुबियाो तो राष्ट्रपति जिब्रान राका, राका इत्येतस्यापि शपथ ग्रहण सरोह सम्मिल तो भविष्य उद्धियों राजनयिक संबंधा पंच सप्तति वर्षा अस्वर्ष समावत यात्रा महत्वपूर्ण अस्ती केन्द्रीय प्रत्यक्ष कर मंडल आयकर अमस्या अंतर्गत अपराधान शमनाय संशोधित मार्गदर्शिका प्रसारिता एता संशोधित मार्गदर्शिका अस्मिन् विषये विद्यमाना सर्वविध मार्गदर्शिका अतिक्रम्य निर्गमदिनांकात् प्रलम्बितानां नूतनानां च आवदनानां कृते प्रवर्तन्ते मार्गदर्शिका विद्यमान बहुविध विद्य। मार्गदर्शकानां जटिलतां न्यूनीकृत्य संयोजन प्रक्रियाया सरलीकरणं कृत्वा संयोजनश्ल्कं न्यूनीकृत्य च हितधारकेभ्य साहाय्यं कुर्वन्ति प्रमुखेष् सरलीकरणेष् अपराधानां वर्गीकरणस्य निर्मूलनम् आवेदनपत्राणां कृते सन्दर्भेष् सीम्न निष्कासनं दोषाणां निवारणार्थ नूतनानाम् आवेदनपत्राणां अनुमति च अन्तर्भवन्ति ક્રિકેટ પ્રતિસ્પર્ધા ભારત ન્યૂઝીલૈ દેશ મધ્ય પ્રથમ નિકષસ્પર્ધાયા તૃતીય દિન અદત બેનગર એમ ચિન્ના સ્વામી ક્રીડાંગણ પુનઃ સમારપ્સ્ય